श्री काळरात्रि दुर्गा अष्टोत्तरशतनामावळि। ॐ चण्डिकायै नमः। ॐ मङ्गलायै नमः। ॐ सुशीलायै नमः। ॐ परमार्थप्रबोधिन्यै नमः। ॐ दक्षिणायै नमः। ॐ दक्षिणामूर्त्यै नमः। ॐ सुदक्षिणायै नमः। ॐ हविप्रियायै नमः। ॐ योगिन्यै नमः। ॐ योगाङ्गायै नमः। ॐ धनुशालिन्यै नमः। ॐ योगपीठधरायै नमः। ॐ मुक्तायै नमः। ॐ मुक्तानां परमागत्यै नमः। ॐ नारसिंहै नमः। ॐ सुजन्मने नमः। ॐ मोक्षदायै नमः। ॐ दूतै नमः। ॐ साक्षिण्यै नमः। ॐ दक्षायै नमः। ॐ दक्षिणायै नमः। ॐ सुदक्षायै नमः। ॐ कोटिरूपिण्यै नमः। ॐ क्रतुस्वरूपिण्यै नमः। ॐ कात्यायिन्यै नमः। ॐ स्वस्थायै नमः। ॐ कविप्रियायै नमः। ॐ सत्यग्रामायै नमः। ॐ बहिःस्थितायै नमः। ॐ काव्यशक्त्यै नमः। ॐ काव्यप्रदायै नमः। ॐ मेनापुत्रै नमः। ॐ सत्यायै नमः। ॐ परित्रातायै नमः। ॐ मैनाकभगिन्यै नमः। ॐ सौदामिन्यै नमः। ॐ सदामायायै नमः। ॐ सुभगायै नमः। ॐ कृत्तिकायै नमः। ॐ कालशायिन्यै नमः। ॐ रक्तबीजवधायै नमः। ॐ दृप्तायै नमः। ॐ सन्तपायै नमः। ॐ रक्तबीजसन्तत्यै नमः। ॐ जगज्जीवायै नमः। ॐ जगद्बीजायै नमः। ॐ जगत्त्रयहितैषिण्यै नमः। ॐ स्वामिकरायै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्रायै नमः। ॐ साक्षात् स्वरूपिण्यै नमः। ॐ षोडशकलायै नमः। ॐ एकपादायै नमः। ॐ अनुबन्धायै नमः। ॐ यक्षिण्यै नमः। ॐ धनधनार्चितायै नमः। ॐ चित्रिण्यै नमः। ॐ चित्रमयायै नमः। ॐ विचित्रायै नमः। ॐ भुवनेश्वर्यै नमः। ॐ चामुण्डायै नमः। ॐ मुण्डहस्तायै नमः। ॐ चण्डमुण्डवधायै नमः। ॐ उद्दतायै नमः। ॐ अष्टम्यै नमः। ॐ एकादश्यै नमः। ॐ पूर्णायै नमः। ॐ नवम्यै नमः। ॐ चतुर्दश्यै नमः। ॐ अमावास्यै नमः। ॐ कलशहस्तायै नमः। ॐ पूर्णकुम्भधरायै नमः। ॐ धरित्यै नमः। ॐ अभिरामायै नमः। ॐ भैरव्यै नमः। ॐ गम्भीरायै नमः। ॐ भीमायै नमः। ॐ त्रिपुरभैरव्यै नमः। ॐ महाचण्डायै नमः। ॐ महामुद्रायै नमः। ॐ महाभैरवपूजितायै नमः। ॐ अस्थिमालाधारिण्यै नमः। ॐ करालदर्शनायै नमः। ॐ कराल्यै नमः। ॐ घोरघर्गरनाशिन्यै नमः। ॐ रक्तदन्त्यै नमः। ॐ ऊर्ध्वकेशायै नमः। ॐ बन्दूककुसुमाक्षतायै नमः। ॐ कदम्बायै नमः। ॐ पलाशायै नमः। ॐ कुङ्कुमप्रियायै नमः। ॐ कान्त्यै नमः। ॐ बहुसुवर्णायै नमः। ॐ मातङ्ग्यै नमः। ॐ वरारोहायै नमः। ॐ मत्तमातङ्गगामिन्यै नमः। ॐ हंसगतायै नमः। ॐ हंसिन्यै नमः। ॐ हंसोज्ज्वलायै नमः। ॐ शङ्खचक्राङ्कितकरायै नमः। ॐ कुमार्यै नमः। ॐ कुटिलालकायै नमः। ॐ मृगेन्द्रवाहिन्यै नमः। ॐ देव्यै नमः। ॐ दुर्गायै नमः। ॐ वर्धिन्यै नमः। ॐ श्रीमहालक्ष्म्यै नमः। इति श्री काळरात्रि दुर्गा अष्टोत्तरशतनामावली सम्पूर्णम्।